विनायक नमो नमः गणपति बाप्पा मोरया प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्त्या वासं स्मरे नित्यम् आयुकामार्थसिद्धये प्रथमं मकरतुण्डं च एकदन्तं नितीयकं तृतीयं कृष्णपिङ्गाक्षं ध्वजभक्तं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमविकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टम नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशैतानि नामानि ते सन्धियं य पठेन्नर न च विघ्नभयं तदय सर्वसिद्धिकरं परा विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी